भगवान् वेङ्कटदेवदेवतं नः श्रीश्रीनिवासपरदेवतं नः श्रीश्रीनिवासपरमं फलं नः श्रीश्रीनिवासकुलदेवतं नः श्रीश्रीनिवासपरमात्मविर्नः प्राप्ये भाग्यलक्ष्मीः करकमले सर्वदादानलक्ष्मीः दोर्गण्डे वीरलक्ष्मीः हृदयदलते कारुण्यलक्ष्मीः खड्गाग्रे सौर्यलक्ष्मीः नवरगनाडम्बरे तेजलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः भजनविजयतां सर्वसाम्राज्यलक्ष्मीः वज्रस्वमायश्यमारोग्यमावेदात् शोभामानं महीयते धान्यं धनं वसुं बहुपुत्रलाभं शतसंवत्सरं समायुः शतमानं भवति शतायुः पुरुषस्तेन्द्रिय देवेन्द्रिये प्रतिष्ठते अनजोर्धं वचयजमानस्य लक्ष्मी पद्मावती देवी समेत श्री प्रसन्न वेंकटेश्वर स्वामी परिपूर्ण अनुग्रह प्रसाद परसिद्ध भवन्तो महान्तो